CNC Design 9951572892 Hyderabad, Kompally. कल्याणम चिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं तन्नमामि संहारकरं नमामि गौरीप्रियमव्ययं तन्नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं दीप्सितानं नमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातितं नमामि तं पापहरं नमामि विश्वस्य नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्व नमामि दानप्रियमिष्टदेवं नमामि